शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। श्रीगुरुभ्यो नमः। अस्माकं इदानीं समासस्य विशेषनियमाः इति प्रकरणं चलति। तत्र पूर्वपदस्यापि नियमाः सन्ति, विशेषनियमाः, उत्तरपदस्यापि विशेषनियमाः सन्ति। यदा पूर्वपदस्य पूर्वोत्तरपदयोः विशेषनियम अवगमनानन्तरं, कारणं तद् बहु महत्त्वपूर्णमस्ति, कारणम् एकैकस्य समासस्य भेदः अस्ति कुत्रचित्। तर्हि एतत् समासाध्ययने अत्यन्तं महत्त्वपूर्णं। तदनन्तरं पुनः एतत् समाप्य वयं यदा समासभेदानां विस्तरेण तत्र द्रष्टुं शक्नुमः। कारणम् आदौ नियमान् तत्र सूचयति, तदनन्तरं पुनः समासभेदविस्तरः भवति इति अत्र सम्प्रदायः। तर्हि अत्र इदानीं वयं तत्र किं दृष्टवन्तः, इदानीं पूर्वोत्तरपदयोः विशेषः इत्यत्र पूर्वपदस्य विशेषान् वयं दृष्टवन्तः गतसप्ताहे। पूर्वपदस्य तत्र सर्वम् अस्माकं चर्चा जाता। पूर्वपदस्य विशेषाः कथं भवन्ति इति तत्र वयं चर्चां कृतवन्तः। इदानीं तदुत्तरम् अस्माभिः उत्तरपदस्य नियमाः कथं भवन्ति, उत्तरपदे यदा एकैक भिन्नभिन्नपदानां के विशेषाः भवन्ति, तस्य प्रयोगे किं द्रष्टव्यमस्ति इत्यादिकम् इदानीम् अग्रिमः विषयः। तदनुसारेण इदानीं वयम् आरम्भं कुर्मः। उत्तरपदस्य नियमाः इति भागं वयं पश्यामः। तत्र उत्तरपदस्य नियमाः इत्यत्र वयं दर्शयामि। उत्तरपदस्य नियमाः इति भवन्तः द्रष्टुं शक्नुवन्ति। एतदपि अस्माकं हस्ते पुस्तकमस्ति, तत्रापि एतदस्ति, अत्रापि अहं दर्शयामि तत्। तर्हि उत्तरपदस्य नियमाः इत्यत्र पश्यतु, तत्र सामान्यः यदा पूर्वं यदा वयं चर्चितवन्तः पूर्वपदस्य विषये, उत्तरपदस्यापि सामान्यनियमाः अपि सन्ति, विशेषनियमाः अपि सन्ति। तत्र सामान्यनियमाः अनन्तरं विशेषनियमाः सन्ति। सामान्यनियमाः सङ्ग्रहेण उक्तमस्ति, विशेषनियमानां विस्तरेण प्रतिपादनमस्ति। तदा उत्तरपदस्य नियमाः द्विधा, सामान्यः अनन्तरं विशेषाः च। तत्र कश्चन नियमः, अत्र सर्वेऽपि नियमाः अत्र न उल्लिखिताः, प्रसिद्धाः नियमाः अत्र उल्लिखिताः सन्ति, सर्वे न सन्ति। कारणं समास प्रकरणमिति अत्यन्त बृहदस्ति, तत्तु पूर्णरूपेण अत्र लघु पुस्तके विवरणं कष्टं। तस्मात् केचन प्रसिद्धाः नियमाः अत्र दर्शिताः सन्ति। तत्र वयं पश्यामः तत्र किं किम् अस्ति इति। तत्र प्रथममस्ति सामान्यनियमः। सामान्यनियमे तत्र प्रतिपादयति, सर्वेषु समासेषु एषः नियमः सम्भवति इति सामान्यनियमः। सर्वेषु समासेषु एषः नियमः सम्भवति। तत्र एवमस्ति, एतत् वयं जानीमः, समासे जाते उत्तरपदस्य विभक्तेः लोपे कृते तत्पदं प्रातिपदिकरूपेण स्थितं भवति इति एकः नियमः। एतत्तु सर्वत्र भवति। यदा वयं जानीमः समासात् पूर्वं पदानि भवन्ति, तत्र पदेषु
प्रातिपदिकमपि भवति, अनन्तरं प्रत्ययः अपि भवति। यदा रामः यदा यदा राज्ञः पुरुषः, राजन्ङस् पुरुषासु इति प्रत्ययः भवति, समासे जाते प्रत्ययानां लोपः भवति इति वयं जानीमः। तत्र समासे जाते, तत्र उत्तरपदस्य अपि एवमेव, समासे जाते उत्तरपदस्य विभक्तेः लोपे कृते तत्पदं प्रातिपदिकरूपेण स्थितं भवति इति अस्ति। दर्शयति तत् कथम् अस्ति इति। ततः परे केचन प्रत्ययाः क्वचित् भवन्ति। यदा प्रातिपदिकं भवति तदनन्तरम् अन्ये केचन प्रत्ययाः कुत्रचित् भवन्ति इति। क्वचित् भवन्ति इत्युक्ते यदा प्रथमं समासः, समासोत्तरं विभक्तिप्रत्ययानां लोपः, लोपोत्तरम् उत्तरपदात् कदाचित् केचन नवीनाः प्रत्ययाः भवन्ति इत्यर्थः। तत्र ते समासान्तप्रत्ययाः इत्युच्यन्ते। समासान्तप्रत्ययाः इति वदन्ति। तेषां नाम अस्ति समासान्तप्रत्ययाः। अर्थात् समासः भवति, समासभवनानन्तरं प्रातिपदिकं भवति, प्रातिपदिकात् केचन प्रत्ययाः भवन्ति। ते प्रत्ययाः समासान्तप्रत्ययाः इत्युच्यन्ते इति नियमः तत्र। यदा उदाहरणाय तत्र दत्तमस्ति, पश्यतु, पथिन् इति शब्दः। पथिन् इति शब्दे तत्र पश्यतु, इकारान्त शब्द नकारान्त शब्दः सः पथिन् इति शब्दः। तत्र तत्र एवमस्ति, पथिन् इति शब्दे पथिन् इति शब्दान्तस्य आ इति प्रत्ययः भवति। तत्र तत्सूत्रमपि तत्र दत्तमस्ति, ऋक्पूरब्धपथामानक्षे इति। यदा यदा अत्र ये नियमाः दर्शयन्ति तेषां सन्दर्भसूत्राणि अपि तत्र दत्तानि भवन्ति। यदा भवन्तः तदपि द्रष्टुं शक्नुवन्ति। यदा तत्र कारणं अहं सर्वाणि सूत्राणि न दर्शयामि, परन्तु अष्टाध्यायी यदि भवतां हस्ते अस्ति भवन्तः तद् द्रष्टुं शक्नुवन्ति। एतत् पश्यतु, इदं सूत्रमस्ति। तत्र केवलम् एकम् उदाहरणं दर्शयामि, तावदेव। पश्यतु, ऋक्पूरब्धपथामानक्षे। पश्यतु, एवं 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 सूत्रमस्ति। तस्य आधारेण तत्र किं भवति, यदा एतस्य आधारेण पथिन् इत्यादिषु तत्र अ इति समासान्त अत्र पश्यतु, पथिन् इति शब्दः अत्र अस्ति एतस्मिन् नियमे। ऋक्, पूर, अप्, धूर तथा पथिन् एतेषु किञ्चन विद्यते, तस्य अ इति समासान्तप्रत्ययः भवति इति अस्ति, इति नियमः अत्र अस्ति। तद् एक विषय सामान्यविषयः। तत्र किमस्ति, यदा तत्र वयं पुनरपि तत्रैव गच्छामः। अत्र पश्यतु, तत्र किं भवति, अ इति प्रत्ययः भवति। आ इति प्रत्ययः भवति चेत् दीर्घः पन्थाः, दीर्घपथः इति भवति। पश्यतु, पन्थाः इति विभक्ति अस्ति, तर्हि दीर्घपथिन् इति भवति। समासः यदा भवति दीर्घपथिन् इति भवति, तर्हि तस्य अन्ते पथिन् इत्यस्य स्थाने तत्र किं भवति, इन् इत्यस्य स्थाने अ इति प्रत्ययः भवति। तर्हि किं भवति, दीर्घपथः इति रूपं भवति। तत्र दीर्घपथः इति दीर्घपथिन्, दीर्घः पन्थाः इति भवति। तस्य समासः भवति चेत् दीर्घपथः इति भवति समासः। तस्य कारणं, तत्र पथिन् इति शब्दस्य अन्ते तत्र किं भवति, अकारः प्रत्ययः भवति, समासान्तप्रत्ययः भवति। पन्थाः इति शब्दः पथिन् इति शब्दस्य प्रथम एकवचनम् अस्ति, तद् भवन्तः जानन्ति। पन्थाः इति शब्दः प्रथम एकवचनम् अस्ति, पथिन् इति शब्दः।
पन्थाः पन्थानौ पन्थानः इति सिद्धरूपं भवति तत्र। रम्यः पन्थाः यस्य सः, रम्यः पन्थाः यस्य सः इति अस्ति। तत्रापि एवमेवं भवति। तत्र रम्यः पन्थाः इत्यत्रापि रम्यपथः इति भवति। रम्यपथः कारणं तत्रापि पथिन् शब्दः रम्यपथिन् इति भवति समासः, रम्यपथिन् इति भवति। तस्य पथिन् इत्यस्य इन् इत्यस्य स्थाने अकारः प्रत्ययः भवति, समासान्तप्रत्ययः भवति। तर्हि रम्यपथः इति प्रथमा एकवचने रूपं भवति। एतादृशं ये प्रत्ययाः भवन्ति तस्य एवं प्रतिपादयति, तस्यैव समासान्तप्रत्ययाः इति तत्र उच्यन्ते। समासान्तप्रत्ययाः एते भवन्ति इति कश्चन नियमः तत्र अस्ति। तदनन्तरम् इदानीं वयम् अग्रे गच्छामः। अग्रे इदानीं पूर्वपदस्य उत्तरपदस्य सामान्यनियमः इति अत्र वयं दृष्टवन्तः। इदानीं विशेषनियमान् प्रति वयं गच्छामः। विशेषाः नियमाः, तत्र विशेषाः इति अस्ति। उत्तरपदस्य विशेषनियमाः, उत्तरपदसम्बन्धिनः विशेषनियमाः बहवः एकैकं समासमधिकृत्यैव प्रवृत्ताः। अर्थात् तत्र पूर्णरूपेण सर्वेषामपि समासानाम् एवं भवति इति नियमः नास्ति। तत् समासभेदानुसारं तत्र विशेषनियमाः अपि भिन्नाः भवन्ति। यदा तत्पुरुषस्य नियमाः केचन भिन्नाः भवन्ति, अन्ये केचन यदा अव्ययीभावसमासः भवति चेत् तस्य भिन्नः नियमः भवति, द्वन्द्वसमासस्यापि भिन्नः भवति। एवम् अत्र एकैकस्यापि समासस्य नियमाः पृथगेव लिख्यन्ते इति अस्ति। अर्थात् एतस्य वैशिष्ट्यं तदस्ति। तर्हि एकैकस्य अस्माभिः द्रष्टव्यं भवति। एकैकं समासं स्वीकृत्य तस्य उत्तरपदस्य विशेषनियमाः के इति तत्र अस्माभिः चर्चनीया भवति। तर्हि तत्र वयं पश्यामः, तत्र तत्पुरुषस्य नियमाः इति प्रथमं। तत्पुरुषसमासे तत्र कथं भवति इति अत्र इदानीं चर्च्यते। एकैकस्य समासस्य वयं पृथक् पृथक् पश्यामः, तदा वयम् अवगन्तुं शक्नुमः तत्र कथं तस्य भेदाः भवन्ति इति। पश्यतु, यदा तत्पुरुषसमासे यदि उत्तरपदरूपेण रात्रिशब्दः भवति इति चिन्तयतु। उत्तरपदं रात्रिशब्दः, तर्हि तत्र कथं नियमः भवति इति चेत् तत्र एवं नियमः अस्ति। सर्व प्लस रात्रि, एकदेश, संख्यात, पुण्य, संख्या, अव्ययेभ्यः परः रात्रिशब्दः तत्र किं भवति? अच् प्रत्ययं प्राप्नोति। अच् इति प्रत्ययः भवति, समासान्तप्रत्ययः भवति रात्रिशब्दात्। तत्र किमस्ति? तत्र एक सूचना अस्ति, एकदेशः इति अस्ति। सर्व इति शब्दः वयं सर्वरात्रः इति प्रयोगः भवति। सर्वारात्रिः सर्वरात्रः इति प्रयोगः भवति, सर्वरात्रि इति न भवति। एतद् वैशिष्ट्यम् एतस्य। कारणं सर्वदा समासं कृत्वा वयं कथं तस्य अन्ते समस्तरूपं कथं भवति? यदा रात्रिशब्दः भवति, सर्व प्लस् रात्रि, सर्वारात्रिः इति भवति तत्पुरुषसमासः। तर्हि सर्वारात्रिः इत्यत्र कथं सर्वरात्रिः इति भवति वा, सर्वारात्रिः इति भवति वा, सर्वरात्रः इति भवति वा इति कन्फ्यूस् भवति। तर्हि तत्र नियमः एषः अस्ति। तर्हि सर्वादिपूर्वकः रात्रिशब्दः अकारान्तः भवति इत्यर्थः। तस्य आशयः एवमस्ति, सर्वादिपूर्वकः रात्रिशब्दः तत्र किं भवति? अकारान्तः भवति, अकारान्तः भवति इत्यर्थः तत्र।
एकदेशः इति तस्य किञ्चित् विवरणमपि तत्र ददाति। एकदेशः इत्यस्य अर्थः प्रथमा तत्पुरुषे सम्भवनीयाः पूर्व, अपर, अथर, उत्तर, मध्य, पश्चिमादि शब्दाः। एकदेशः इति तत्र उल्लेखः अस्ति। तत्र तस्य आशयः एवमस्ति, एते शब्दाः, के शब्दाः? पूर्व, उत्तर, अपर, अथर, मध्य, पश्चिमादि शब्दाः। तत्र एकदेश इत्यनेन पुण्य इति पुण्य, संख्यात इति संख्यात, अनन्तरं गणित इत्यर्थः संख्यात, निश्चित इति, अनन्तरं संख्या इति वयं जानीमः, अव्ययमपि वयं जानीमः। तर्हि तत्र एकैकस्य एकैकम् उदाहरणमपि तत्र दत्तमस्ति। पश्यतु, यदा सर्वशब्दस्य उदाहरणं वयं तत्र एतस्यापि सूत्रमस्ति। एतत् सर्वं केवलं कल्पनामात्रं नास्ति, एतस्य सर्वस्यापि नियमाः सन्ति। यदा एकवारम् एतत् दर्शयामि अहम्। एतत् पश्यतु, एतत् सूत्रमस्ति। इदं सूत्रं तत्र अस्ति। किमस्ति तत्र? अहः सर्वैकदेश संख्यात पुण्याच्च रात्रेः इति। अहः सर्वैकदेश संख्यात पुण्याच्च रात्रेः। इदं सूत्रस्य उच्चारणम्। अहः सर्वैकदेश संख्यात पुण्याच्च रात्रेः। पश्यतु, अत्र सर्व एतत् पूर्वं मया प्रतिपादितं सर्वं तत्र अस्ति। यस्य तत्पुरुष समासस्य पूर्वपदम् अहन्, सर्व, संख्यात, पुण्य एतेषु कश्चन शब्दः, उत एकदेशवाचक शब्दः, संख्यावाचक शब्दः, अव्ययवाचक शब्दः अस्ति। तथा च उत्तरपदं रात्रि इति शब्दः अस्ति। तस्मात् अच् प्रत्ययः समासान्त प्रत्ययः भवति इति तत्र नियमः। एतस्य उदाहरणानि अपि सर्वाणि अत्र दत्तानि सन्ति। एवमस्ति। एषः एतद् अष्टाध्यायी मध्ये इदं सूत्रमस्ति। तत्र अच् प्रत्ययः भवति इति तत्र उक्तं। वयं पुनरपि तत्रैव गच्छामः। तत्र रैट्। तर्हि एतम् उदाहरणं वयं पश्यामः। अत्र उदाहरणानि दत्तानि सन्ति। एतानि उदाहरणानि सन्ति। यदा पूर्वोक्तप्रकारेण तत्र सर्वाणि उदाहरणानि दत्तानि सन्ति। किमस्ति पश्यतु। सर्वा रात्रिः, पश्यतु, रात्रिशब्दः अस्ति। सर्वरात्रः इति प्रयोगः भवति। द्वितीयम् उदाहरणम् एकदेशस्य उदाहरणं दत्तं। पूर्वं रात्रेः, पूर्वरात्रः, संख्याता रात्रिः, संख्यातरात्रः, पुण्यारात्रिः, पुण्यरात्रः, नवानां रात्रीणां समाहारः। तत्र कथं पश्यति? द्वन्द्वः तत्र समाहारार्थे अस्ति। नवरात्रम्, अतिक्रान्तः रात्रि, अतिरात्रः। तत्र अव्ययस्य उदाहरणं तत्र दत्तमस्ति। अति इति अव्यययोगे भवति। संख्या भवति चेत् नवानां रात्रीणां समाहारः। तत् सूत्रम् अन्येपि तत्पुरुषस्य नियमाः प्रतिपादयन्ति, परन्तु सूत्रे किम् अस्ति? एते शब्दाः अपि आगताः इति तदपि अत्र दत्तमस्ति। अन्यथा तस्य इदानीम् अत्र अवतरण एतस्य आवश्यकता नास्ति, परन्तु सूत्रसन्दर्भानुसारं तेषामपि नवरात्रम् अनन्तरम् अतिरात्रः इति शब्दद्वयमपि तत्र दत्तमस्ति। परन्तु अत्र कश्चन वैशिष्ट्यमस्ति। एतद् द्वित्रिशब्देषु यदा उदाहरणं शुभरात्रिः इति शब्दः अस्ति, तत्र एतस्य नियमस्य प्रसक्तिः नास्ति। तस्मादेव तत्र समासे शुभरात्रिः इति प्रयोगः भवति। शिवरात्रिः इति प्रयोगः अस्ति, तत्र शिवरात्रः इति प्रयोगः न भवति। तत्र शिवरात्रि इत्येव भवति। कारणं तेषां शब्दानाम् उल्लेखः अत्र नास्ति। यदा अत्र अह, सर्व, एकदेश, संख्यात, पुण्य, संख्या, अव्ययेभ्यः परः रात्रिशब्दः, सर्वत्र रात्रिशब्दस्य एवं नियमः नास्ति।
यत्र यत्र रात्रिशब्दः अस्ति तत्र तत्र अच् प्रत्ययः भवति इति नियमः नास्ति। ये शब्दाः पूर्वं भवन्ति सर्व एकदेश संख्यात पुण्य संख्या अव्ययेभ्यः परः रात्रिशब्दः अच् प्रत्ययः भवति, अन्यत्र नास्ति। तस्मादेव शुभरात्रिः शिवरात्रिः इत्यादौ अस्य नियमस्य प्रसक्तिः नास्ति इति कृत्वा तत्र इकारान्तः स्त्रीलिङ्गः भवति। तत्र इकारान्तशब्दः भवति स्त्रीलिङ्गशब्दः भवति इति नियमः। अहन् शब्दस्य एवं भवति अहोरात्रः इति उदाहरणं भवति। तदत्र दत्तं नास्ति, तदा कदाचित् पुस्तकस्य टिप्पणी मध्ये अस्ति। अहं शब्दस्य उदाहरणं तत्र उक्तमस्ति। किं तत्र अहोरात्रः इति तस्य उदाहरणम् अस्ति। अहोरात्रः इति। महोदय, अहोरात्रः नपुंसकलिङ्गे अस्ति किल? अहोरात्रः द्वन्द्वसमासः, सत्यम्। अहोरात्रम् इति नास्ति महोदय। सत्यं सत्यम्, अहोरात्रं, रैट् क्षम्यताम्, अहोरात्रम् इत्येव भवति। तत्र अहोरात्रः इति न भवति, अहोरात्रम् इति नपुंसकलिङ्गे भवति तस्य प्रयोगः, क्षम्यताम्। एतदेव तत्र इदानीम् इतोपि किञ्चित् विवरणम् अग्रे ददति। तत्र अहोरात्रम् इत्यस्य किञ्चित् एतेषाम् अन्य केचन नियमाः वदन्ति। तत्र राजन् शब्दः, अहन् शब्दः, सखी शब्दः एतेषां विषये किञ्चित् प्रतिपादयति। तत्र एवमस्ति, राजन् शब्दः, अहन् शब्दः, सखी शब्दश्च तत्पुरुषान्ते श्रूयमाणाः किं भवति इति अस्ति, टच् प्रत्ययं प्राप्नुवन्ति इति अस्ति। राजन् शब्दः, अहन् शब्दः, सखी शब्दश्च तत्पुरुषस्यान्ते श्रूयमाणाः, तत्र समासान्त प्रत्ययः भवति, टच् प्रत्ययः भवति। समासान्त प्रत्ययः तत्र टच् प्रत्ययः इति समासान्त प्रत्ययः। तत्र कथं भवति इति पश्यामः। इत्युक्ते टच् प्रत्ययः भवति, अच् प्रत्ययः भवति चेत् समानमेव भवति, स्वरभेदः भवति, तावदेव। तत्र अनन्तरं तत्र किमस्ति, तत्र द्वित्रिविषय प्रत्ययेषु अनुबन्धानां योजनं विशेषकार्यनिमित्तं भवति। यदा तद्भवन्तः पृच्छन्ति, यदि उभयत्रापि अ इत्येव भवति चेत् एकत्र अच् इति भवति, अपरत्र टच् इति प्रत्ययः किमर्थम् इति प्रश्नः तु भवत्येव। कारणम् उभयतापि अच् प्रत्ययः भवतु, अन्ते अ इति भवति, टच् प्रत्ययः अपि भवतु, अन्ते अ इत्येव भवति। कारणं टकारस्यापि लोपः भवति, चकारस्यापि लोपः। परन्तु प्रत्ययानां योजनम् आचार्यः विशेषकार्यसिद्धिनिमित्तम् आचार्यः कृतवान् अस्ति। तत्र स्त्रीप्रत्ययनिमित्ताय, अन्यथा स्वरनिमित्तम्, अधिकतया स्वरनिमित्तमेव अस्ति। सर्वेषामपि शब्दानां स्वरे नियमाः भवन्ति, तदनुसारेणैव प्रत्ययः भवति। परन्तु टकारः इत्यभवति चेत् तत्र स्त्रीप्रत्यये अपि भेदः भवति, ङीप् प्रत्ययः भवति इति अस्ति। टिट्ठाणञ् मात्रच् इत्यादि नियमाः सन्ति। तत्र सः विषयः भिन्नः, केवलम् अहं सूचनार्थं दत्तवान्। कारणं ये सामान्यं पठन्ति तेषां मनसि कश्चन विचारः एवं भवितुम् अर्हति। अरे अच् इति भवति चेदपि अ भवति, टच् इति भवति चेदपि अ भवति चेत् किमर्थम् अच् टच् इति भिन्नं भिन्नम् इति संशयः भवितुम् अर्हति। तर्हि एवम् आचार्यः भिन्नं भिन्नं यदि कृतवान् तर्हि तस्य भिन्न भिन्न उद्देशः भवत्येव। तर्हि तत् शास्त्रपठनसन्दर्भे भवति। अत्र तु अहं पूर्वमेव सूचितवान् अस्मि, अत्र तु सिद्धान्तकौमुदी वा काशिकाधारेण अयं वर्गः नास्ति इति कृत्वा अहं तस्मिन् विषये इदानीं विवरणं न करिष्यामि। तद् अग्रे भवन्तः यदा शास्त्राध्ययनं कुर्वन्ति तत्र तु भवत्येव। त्रयोपि अकारान्तः भवन्ति इत्यर्थः। तस्य कृते सूत्रं तत्र दत्तमस्ति।
राजाः सखिभ्यश्टच् इति सूत्रम्। तत्सूत्रं सिद्धान्तकौमुद्यां भवन्तः द्रष्टुं शक्नुवन्ति। टच् इति अस्ति। टच् इति भवति चेत् तत्र किं भवति? अ इति अवशिष्यते। टकारस्यापि लोपः भवति, तत्र अकारस्यापि लोपः भवति। तत्र अवशिष्येत ट अ इति अवशिष्येत। उदाहरणं पश्यतु। तत्र किमस्ति? राजन् इति शब्दः देवानां राजा इति भवति। देवानां राजा। तर्हि समासः भवति चेत् प्रातिपदिक देवानां राजा इत्यत्र समासः भवति। समासः भवति चेत् किम् अवशिष्यते? देवराजन् इति अवशिष्येत। देव प्लस् राजन् इति भवति। तर्हि तत्र केचन नियमाः भवन्ति। तत्र एवमस्ति, देव अनन्तरं राजन् इति भवति, तस्मात् टित् प्रत्ययः भवति। यदि भवतां कौतुकमस्ति चेत् दर्शयामि, एकं दर्शयामि तावदेव, कारणम् अधिकं तत्र दर्शयितुम् इदानीम् एकक्षणम्। कारणम् एतत् पूर्णविवरणं कर्तुम् अहं गच्छामि चेत् महान् समयः भवति, अहं जानामि। तावन् समयः अस्माकं हस्ते नास्ति। जस्ट् एकनिमेषं कथं भवति इति दर्शयामि। तत्र किमस्ति? यदा तत्र एवं नियमः अस्ति, किमस्ति? देव इति भवति। देव इति भवति। तदनन्तरं किं भवति? राजन् इति भवति। पश्यतु, राजन् इति हलन्तशब्दः भवति। हलन्तशब्दः भवति राजन् इति। पूर्वं तु देवानां राजा इति आसीत्। देवा अनन्तरं तस्य प्रत्ययानां लोपः जातः। देव आम् इति प्रत्ययः, अनन्तरं राजन् एवमस्ति। यदा अलौकिकविग्रहं वयं पश्यामः तर्हि एवं भवति। देव आम् नस् ओस् आम् इति अस्ति। राजन् केवलं दर्शयामि कथं भवति इति। केवलम् एतदस्ति। पश्यतु, इदानीं समासः जातः चेत् तत्र किं भवति? आम् इति निर्गच्छति, सु इत्यपि निर्गच्छति। प्रत्ययद्वयोः अपि लोपः भवति। लोपः भवति चेत् किं भवति? देव राजन् इति भवति। राइट? एवं भवति। तस्मात् इदानीं टच् प्रत्ययः भवति। टच् प्रत्ययः इत्युक्ते तत्र अ इति अवशिष्यते। राइट? टच् प्रत्यये अ इति अवशिष्यते। तद् वयं जानीमः, कारणम् अ इति अवशिष्यते। इदानीं किमस्ति? तत्र इदानीं तत्रैव नियमः। यदा सः प्रत्ययः टच् अस्ति इति कृत्वा सः टकारः इत् अस्ति। टकारः इत् अस्ति चेत् टित् भवति। तत् टकारः इत्युक्ते टित् भवति। टित् भवति चेत् तत्र एवं भवति, अन्तिमस्य तत्र टि इत्यस्य तत्र लोपः भवति। यदा अत्र किं भवति? एतस्य नियमः अस्ति। तदनुसारेण तत्र किं भवति इत्युक्ते तत्र किं भवति? अत्र अन्तिमस्वरः राजन् शब्दस्य, तदनन्तरं व्यञ्जनं। तद् व्याकरणशास्त्रे टि इति वदति। तत् अर्थात् व्याकरणशास्त्रे तस्य एका संज्ञा अस्ति, टि इति संज्ञा अस्ति। अर्थात् अन्तिमस्वरोत्तरं यदि व्यञ्जनम् अस्ति चेत् तद् मिलित्वा अत्र टि इति एकः भागः। टि इत्युक्ते राजन् शब्दस्य अन् इति भागः। राजन् शब्दस्य अन् इति भागस्य लोपः भवति। तर्हि तत्र एवं भवति। किं भवति? एवं भवति। एवं भवति। अन् इति भागस्य तद् दर्शयितुमेव तथा अत्र लोपः भवति इति तस्य निमित्तमस्ति टित्। टच् इत्यत्र टकारः तदर्थं निमित्तमस्ति। तद् टित् अस्ति इति कृत्वा इदानीं किं भवति?
मिलित्वा देव एवं भवति, देवराज इति भवति। तस्मात् प्रथमा एकवचने सुप्रत्ययः भवति, देवराजः इति तत्र रूपं भवति इति अस्ति तत्र नियमः। देवराजः इति एवं नियमः भवति। एवं तस्य प्रक्रिया तत्र एवम् अस्ति। एवं विसर्गः भवति, देवराजः इति तत्र प्रक्रिया भवति। एतदेव दर्शयितुम् इष्टवान्। किमर्थं तत्र टच् इत्यादिकं तत्र एकः प्रश्नः अस्ति, क्षम्यतां। प्रथमः सु लोप अस्ति, आम सु लोपः अस्ति, अनन्तरं किमर्थं सु आगच्छति अन्त देवराज सु देवराजः? सु प्रथमे पङ्क्तिये लोपः भवति वा? तत्र एवमस्ति। सः प्रश्नः बहु उत्तमः प्रश्नः। देवराज इति भवति चेत् दर्शयामि। इदानीं प्रत्ययः नास्ति, प्रत्ययानां लोपः जातः, रैट्? देवराज इत्येव अस्ति। यदा तत्र यदा पुनः तस्य समासोत्तरं पुनः प्रातिपदिकसंज्ञा भवति। प्रातिपदिकसंज्ञा भवति। कृतधितसमासः। यस्, एषः तस्य नियमः। पश्यतु, प्रातिपदिकम् इति संज्ञा भवति। पुनः कृत्प्रत्ययान्तशब्दानां, तद्धितप्रत्ययान्तशब्दानां तथा सामासिकशब्दानां प्रातिपदिकम् इति संज्ञा भवति। अस्तु महोदय, प्रातिपदिकसंज्ञा भवति चेत् तस्मात् प्रत्ययेन विना प्रयोगः तु न भवति। यदा समासः भवति चेदपि देवराज इति अस्ति, अत्र देवराज इति प्रयोगः न भवति। तस्य प्रत्ययः तु आवश्यकः एव। प्रथमा द्वितीया तृतीया इत्यादि तत्र दर्शनीयं चेत् प्रत्ययः तु करणीयः एव। तर्हि तस्य प्रातिपदिकसंज्ञा भवति, प्रातिपदिकसंज्ञोत्तरं तत्र प्रत्ययः भवति। एवं नियमः तत्र ज्ञातं स्यात्। अस्तु, धन्यवादः। तर्हि इदानीं तत् केवलम् अहम् एकम् उदाहरणं दर्शितवान्, कारणं सर्वेषामपि प्रक्रिया दर्शयनम् इति अत्र सरलम् अत्र नास्ति। तेन कारणेन केवलम् एकम् उदाहरणं तत्र दर्शितवान् अहं। तत्र पश्यतु, त्रयोपि अकारान्ताः भवन्ति इत्यर्थः। तावत्पर्यन्तं वयं चर्चां कृतवन्तः, रैट्? इदानीं वयम् अग्रे गच्छामः। तस्य उदाहरणानि अपि आरब्धानि मया। पश्यतु, तच्च देवानां राजा देवराजः, सप्तानाम् अहनां समाहारः सप्ताहः। तत्र अहन् इति शब्दः भवति अन्ते, परन्तु यदा समासः भवति चेत् सप्ताहः इति भवति। कृष्णस्य सखा, मूलशब्दः सखी इति शब्दः। सखी इति प्रातिपदिकमस्ति। कृष्णस्य सखा, तत्र पुल्लिङ्गे सखा इति भवति, कृष्णसखः इति भवति। तत्रापि अकारान्तः भवति। कृष्णस्य सखा, कृष्णसखः इति तत्र नियमः भवति। अपरः कश्चन नियमः, गोशब्दः। गोशब्दस्य कथं भवति इति अस्ति। तत्र एवमस्ति, तत्पुरुषान्ते श्रूयमाणः गोशब्दः टच् प्रत्ययं प्राप्नोति। तत्पुरुषस्य अन्ते यदि गोशब्दः भवति तस्य टच् प्रत्ययं प्राप्नोति इति अस्ति। तत्र पुल्लिङ्गे अकारान्तः भवति, स्त्रीलिङ्गे ईकारान्तः च भवति। तत्र पुल्लिङ्गे अकारान्तः भवति, स्त्रीलिङ्गे तस्य एवमस्ति, तस्य नियमः अस्ति गोरतद्धितलुकि इति एकः नियमः, व्याकरणसूत्रं तत्र दत्तमस्ति। पुल्लिङ्गे अकारान्तः, स्त्रीलिङ्गे ईकारान्तः च भवति इत्यर्थः। टच् प्रत्ययः भवति, अत्रापि टच् प्रत्ययः भवति। उदाहरणं पश्यतु, तत्र उत्तमः गौः। कारण गौः इति शब्दः पुल्लिङ्गेपि अस्ति, गौः इति शब्दः स्त्रीलिङ्गेपि अस्ति। तेन कारणेन उभयमपि वयं पश्यामः। उत्तमः गौः कथं भवति?
तत्र गौ इति शब्दः तस्माद् अ भवति तर्हि उत्तमः गौः तत्र रूपं भवति उत्तमगवः इति रूपं भवति तत्र उत्तमगवः स्त्रीलिङ्गे श्रेष्ठा गौः इति अस्ति स्त्रीलिङ्गे भवति श्रेष्ठा गौः तत्र श्रेष्ठगवी इति रूपं भवति श्रेष्ठगवी इति भवति तदेव उक्तं स्त्रीलिङ्गे ईकारान्तः भवति तत्पुरुषविषये अयं नियमः अस्ति तत्पुरुषस्य नियमः एषः तर्हि गौ शब्दस्य अयं विशेषः कारण मूलशब्दः गो इति अस्ति तर्हि गो इति शब्दात् अ इति प्रत्ययः भवति टच् अ तर्हि तत्र एचोयवायावः इति नियमः ओकारस्य वयं सन्धि मध्ये पठितवन्तः ओकारस्य स्थाने अवादेशः भवति तर्हि उत्तमगवः इति भवति तत्र यदा स्त्रीलिङ्गे ङीप् प्रत्ययः भवति तर्हि श्रेष्ठगवी इति तत्र रूपं भवति इति आशयः नौ शब्दस्य वैशिष्ट्यं कथयति तत्रापि एवमस्ति द्विगुसमासस्य अन्ते अर्धशब्दात् च परं श्रूयमाणः नौ शब्दः टच् प्रत्ययं प्राप्नोति किं किमस्ति द्विगुसमासः तत्पुरुषविषयः एव द्विगुसमासस्य अन्ते अनन्तरम् अर्धशब्दात् च परं श्रूयमाणः नौ शब्दः टच् प्रत्ययं प्राप्नोति नौ शब्दः अकारान्तः भवति इत्यर्थः तत्र सूत्रं नावो द्विगोः अनन्तरम् अर्धाच्च इति नियमद्वयं सूत्रद्वयं नावो द्विगोः भवन्तः सूत्राणि तु भवन्तः अपि द्रष्टुं शक्नुवन्ति भवतां यदा एतद् अष्टाध्यायी.com मध्ये अपि भवन्तः द्रष्टुं शक्नुवन्ति सर्वाणि सूत्राणि अहम् इदानीं विवरणं न करिष्यामि शब्दः अकारान्तः भवति इत्यर्थः टच् तिसृणां नावां समाहारः तिसृणां नावां समाहारः किं भवति त्रिनावम् इति रूपं भवति तत्र त्रिनावम् इति 3 + 9 + आ यदा आवादेशः भवति त्रिनावम् इति भवति अर्धं नावः अर्धनावम् इति भवति उभयत्रापि टच् प्रत्ययः भवति नौ इत्यस्मात् नौ इति शब्दः तस्मात् अ इति भवति टच् प्रत्ययः भवति चेत् अ इति भवति एचोयवायावः इति सूत्रेण तत्र आवादेशः भवति अर्धनावम् इति रूपं भवति इति एतावान् नियमः तत्पुरुषस्य केचन विशेषनियमाः अत्र प्रतिपादिताः तत्र समासान्तप्रत्ययस्य अपवादाः तत्पुरुषे इदानीं केचन अपवादप्रत्ययाः अपि भवन्ति तत्र किमस्ति इति वयं पश्यामः तद्वैशिष्ट्यं तदपि ज्ञातव्यम् अस्माभिः यदा वयं तत्र पूर्वं दृष्टवन्तः तत्र किमस्ति यदा राजन् शब्दविषये वयं दृष्टवन्तः टच् प्रत्ययः भवति इति तत्र देवराजः इत्यादि प्रयोगं वयं दृष्टवन्तः परन्तु यदा उदाहरणाय शोभनः राजा शोभन इत्यर्थे सु इति भवति सुराजः इति प्रयोगः न भवति सुराजा इति प्रयोगः भवति तत्र अपवादः अपि अस्ति पश्यतु सु अतिशब्दौ इति अस्ति यत्र सु प्रत्ययः सु इति शब्दः अति इति शब्दः भवति यदा पश्यतु यदा पूजनार्थे सु अति शब्दो भवतः ताभ्यां परः शब्दः समासान्तं प्रत्ययं न प्राप्नोति इति नियमः तत्र अच् प्रत्ययः न भवति यदा वयं पूर्वं यः कोऽपि वा प्रत्ययः भवतु तन्न भवति तत्र केषां शब्दानां योगे सु इति शब्दः पूजनार्थक सु पूजनार्थक अति एतौ शब्दौ भवतः तत्र ताभ्यां परः शब्दः समासान्तप्रत्ययं न प्राप्नोति अपवादनियमः एषः
न पूजनात् इति नियमः अस्ति। न पूजनात् तस्मात् पश्यतु अत्र शोभनः राजा तत्र यदा नकारान्त एव भवति तत्र अकारान्तः न भवति। शोभनः राजा सुराजा राजा राजानौ राजानः एवमेव सुराजा सुराजानौ सुराजानः इति सिद्धरूपं भवति। सुराजः सुराजौ सुराजः इति सिद्धरूपं न भवति। यदा वयं महाराजः इति पठितवन्तः तद्वत् न भवति। अत्र पश्यतु अतिशयितः राजा अतिशयितः राजा अतिराजा इति रूपं भवति। अतिराजः इति न अतिराजा इति भवति। एतद् वैशिष्ट्यं कारणं तत्र नियमः अस्ति न पूजनात् इति नियमः। किं शब्दस्य योगे कथं भवति इति अस्ति। किं शब्दः तत्र किं शब्दः किं भवति। किं शब्दः कुत्सितार्थेपि किं शब्दस्य प्रयोगः अस्ति। यदा उदाहरणं किं पुरुषः इत्यत्र किम् इति शब्दः निन्दां सूचयति। निन्दार्थकः शब्दः। यदा पश्यतु कुत्सायां यः किं शब्दः तस्मात् परः शब्दोऽपि समासान्तप्रत्ययं न प्राप्नोति इत्यर्थः। किमः क्षेपे इति सूत्रं। क्षेपः इत्युक्ते कुत्सा निन्दा। किमः क्षेपे इति तत्र अस्ति। पश्यतु एवमस्ति। तस्य उदाहरणं पश्यतु कुत्सितः राजा किं राजा इति प्रयोगः। किं राजः इति न। अन्यथा वयं सामान्यमेव पठामः नकारान्तः राजन् शब्दः समासस्य अन्ते भवति चेत् अकारान्तः भवति इति सामान्यनियमः। परन्तु सर्वत्र तद् अप्लिकबल् नास्ति। तत्तु स्कूल् लेवल् मध्ये वयं पाठयामः भिन्नः विषयः। परन्तु सर्वत्र तद् न भवति। कुत्सितः राजा किं राजा एतत् पश्यतु। सखी शब्दस्यापि एवमेवं भवति। तत्रापि टच् प्रत्ययः न भवति। कुत्सिता सखा तत्र किं भवति। किं सखा इति भवति प्रयोगः। कुत्सिता गौः किं गौः इति भवति। कुत्रापि समासान्तप्रत्ययः नास्ति। अन्यत्र सर्वत्र वयं दृष्टवन्तः सर्वत्र टच् प्रत्ययः भवति स्म। गो शब्दात् अपि टच् प्रत्ययः भवति स्म। परन्तु अत्र यदि पूर्वं कुत्सार्थक किं शब्दः भवति चेत् समासान्तप्रत्ययः न भवति इति अत्र नियमः। अग्रे नै समासः। नै इति पूर्वपदे भवति चेत् कथं नियमः भवति तद्वयमपि जानीमः। एतत् प्रसिद्धमस्ति। एतत्तु सर्वे जानन्ति। नञ् पूर्वपदौ क्षम्यतां तत्र एकः वर्णः लुप्तः। नै पूर्वपदः इति विषयः तत्र अस्ति। तत्र वर्णः अस्तु भवन्तः तथा इदानीं अहं तस्य कृते अधिकसमयं न करिष्यामि। नै इति शब्दस्य प्राप्तिनिमित्तं किञ्चित् कष्टमस्ति। कारणं मुद्रणे स वर्णः एतद् फोण्ट् मध्ये कुत्र अस्ति इति न ज्ञायते। तेन कारणेन कदाचित् न कृतं स्यात्। अस्ति रैट् एवमस्ति। एवम् अत्र आगतं खलु। आं महोदय। नै पूर्ववतः तत्पुरुषः समासान्तप्रत्ययं न प्राप्नोति।
तत्र कथमस्ति नैपूर्वपदः सत्पुरुषः अपि समासान्तप्रत्ययं न प्राप्नोति पथिन् शब्दस्तु विकल्पेन तत्रापि एवमस्ति नै तत्पुरुषात् इति एकः सूत्रं पथो विभाषा इति अपरं सूत्रं तत्रापि एवं नियमः पश्यतु यदा नैपूर्वपदादपि समासान्तप्रत्ययं न राजा न राजा अराजा इति भवति न राजा अराजा अराजः इति न भवति न राजा अराजा न सखा असखा न पन्थाः तत्र वैकल्पिकमस्ति पथिन् शब्दः भवति चेत् तत्र वैकल्पिकं भवति तत्र समासान्तप्रत्ययः कुत्रचित् भवति विकल्पेन भवति इत्यर्थः अपन्थाः इत्युक्ते तत्र टच समासान्तप्रत्ययः न भवति चेत् अपन्थाः समासान्तप्रत्ययः भवति चेत् अपथम् इति अपथं नपुंसकम् इति नियमानुसारं तत्र नपुंसकलिङ्गम् अस्ति तत्रापि एकं सूत्रमस्ति अपथं नपुंसकम् इति सूत्रमस्ति अन्यथा पुल्लिङ्गे भवति तत्र अपथशब्दः नपुंसकलिङ्गे तस्य प्रयोगः अस्ति एवं एतावन्तः तत्र नियमाः दर्शिताः एतावत्पर्यन्तम् इदानीं तत्पुरुषसमासस्य नियमाः तत्र दर्शिताः बहुव्रीहेः नियमाः सन्ति अग्रे बहुव्रीहिसमासेपि एवम् उत्तरपदस्य विशेषनियमाः सन्ति ते के सन्ति इति पश्यामः यदा धर्मशब्दः बहुव्रीहिसमासे तत्र कश्चन प्रत्ययः भवति धर्मशब्दान्तः बहुव्रीहिः अनिच् प्रत्ययं प्राप्नोति अनिच् इति प्रत्ययः भवति अनिच् इत्यत्र किं भवति इत्युक्ते अन् इति अवशिष्यते तत्र चकारस्य लोपः भवति नकारस्यापि लोपः इकारस्यापि लोपः भवति तर्हि अन् इति अवशिष्येत तत्र किं भवति नकारान्तशब्दः भवति बहुव्रीहौ धर्मशब्दः नकारान्तः भवति इत्यर्थः तत्र सूत्रमस्ति धर्मादनिच् केवलात् इति सूत्रम् धर्मादनिच् केवलात् इति तत्र नियमः अस्ति तर्हि पश्यतु अनिच् इति अस्ति प्रत्ययः समासान्तप्रत्ययः कथं भवति इति पश्यतु अन् प्रत्ययान्तः भवति दृष्टः धर्मः येन सह दृष्टधर्मा इति भवति मूलशब्दः किं भवति अन् प्रत्ययान्तः भवति धर्मन् इति भवति मूलशब्दः किं भवति दृष्टधर्मन् इति भवति प्रातिपदिकं तस्य प्रथम एकवचने दृष्टधर्मा इति भवति प्रथम एकवचनं तत् ज्ञातव्यं प्रातिपदिकं किं भवति दृष्टधर्मन् इति प्रातिपदिकं भवति अन् अन्ते भवति दृष्टधर्मन् दृष्टधर्मा दृष्टधर्माणौ दृष्टधर्माणः इति सिद्धरूपं भवति वर्मा वर्माणौ वर्माणः इत्यादिवत् दृष्टधर्मा दृष्टधर्माणौ दृष्टधर्माणः इति सिद्धरूपं भवति तद् एकः नियमः धर्मशब्दविषये इतोपि तत्र अपरः कश्चन अनिच् विषयः इच् प्रत्ययस्य एकमस्ति इच् प्रत्ययः एकमस्ति पश्यतु एतत् तदेव तत्र दत्तमस्ति व्यतिहारलक्षणः इच् प्रत्ययं प्राप्नोति व्यतिहारलक्षणः इति वयं जानीमः यदा यदा मुष्टा मुष्टि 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 इत्यादि केशा केशी इत्यादिकं वयं जानीमः न तदेव व्यतिहारलक्षणः इति तत्पूर्वम् अस्माभिः चर्चितमस्ति व्यतिहारलक्षणः इच् प्रत्ययं प्राप्नोति अव्ययं च भवति इच् कर्म व्यतिहारे इति इच् कर्म व्यतिहारे इति तत्र सूत्रमस्ति तत्र कथं भवति इति वयं पश्यामः इच् इत्यत्र इ इति अवशिष्येत प्रत्ययः इच् भवति चेत् तत्र किं भवति किम् अवशिष्येत इ इति भवति चकारस्य लोपः भवति
चकारस्य लोपः भवति तत्र इति नियमः। तर्हि तत्र उदाहरणाय दण्डैः दण्डैः प्रहृत्य इदं युद्धं प्रवृत्तम्। पश्यतु तत्र दण्डशब्दः अस्ति, अकारः अस्ति अन्ते, दण्ड दण्ड दण्डादण्ड इति भवति। तर्हि अकारस्य स्थाने तत्र इ भवति, दण्डादण्ड इति भवति। तर्हि इकारान्तः भवति दण्डादण्डि इति भवति। तत्र विधिकारलक्षणमस्ति, दण्डैः दण्डैः प्रहृत्य इदं युद्धं प्रवृत्तम् इत्यर्थे किं युद्धम् इति चेत् दण्डादण्डि, केशाकेशी इत्यादिकं वयं जानीमः खलु, तद्वत् दण्डादण्डि इति अस्ति। तर्हि तत्र एवं भवति। एवमेव तस्य विषयः। धनुशब्दः, धनुशब्दः इति अस्ति। धनुशब्दस्य वैशिष्ट्यं, धनुशब्दान्तः बहुव्रीहिः अनङ् प्राप्नोति। अनङ् इत्युक्ते अन् इति भवति अन्ते, अनङ् इत्युक्ते अन्ते धनुशब्दः। तत्र सूत्रं धनुषश्च इति सूत्रं। धनुशब्दान्तः बहुव्रीहिः अनङ् प्राप्नोति इति अस्ति। तत्र धनुशब्दः नकारान्तः भवति इत्यर्थः। अनङ् अन्। पश्यतु अत्र गाण्डीवं धनुः यस्य सः, गाण्डीवधन्वा इति भवति। अर्जुनः, गाण्डीवधन्वा इत्युक्ते अर्जुनः, अर्जुनस्य पर्यायवाचकशब्दः। गाण्डीवं धनुः यस्य सः इति गाण्डीवधनु, तस्मात् किं भवति, धनुशब्दः तत्र तस्मात् अनङ् आदेशः भवति। तर्हि अनङ् आदेशः भवति चेत् धन्वान् इति भवति, धन्वन् इति भवति मूलशब्दं। गाण्डीवधन्वन्, गाण्डीवधन्वन् इत्यस्य प्रथमा एकवचने गाण्डीवधन्वा इति भवति। अपरः शब्दः जाया शब्दः। जाया इति शब्दः पत्नी इत्यर्थे। जाया शब्दान्तः बहुव्रीहिः नि इति आदेशं प्राप्नोति। निङ् इति भवति मूलतः, निङ् इति अस्ति आदेशः। तत्रापि एवं किञ्चित् मुद्रणदोषः जातः। अत्र नि नास्ति, एवम् अस्ति। इति अस्ति, पश्य, निङ् इति अस्ति मूलतः आदेशः। निङ् आदेशं प्राप्नोति। जायायां निङ् इति अस्ति। नि इति किमर्थम् उक्तम् इति, नि इत्येव नि इति अवशिष्यते तत्र। अर्थात् निङ् इत्यस्य नि इति भवति, नि इति भवति। तर्हि तत्र कथं भवति इति पश्यामः। यदा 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 वयं यदा कौसल्यायाः कौसल्या जाया यस्य सः, कौसल्या जाया यस्य सः, यदा यदा श्रीरामस्यापि पर्यायमस्ति जानकी जानी इत्युक्ते जानकी जानीहि इत्युक्ते रामः, जानक्याः पतिः इति। कौसल्या जाया यस्य सः इति कौसल्या जानीहि इति भवति। तत्र जाया इत्यस्य निङ् आदेशः भवति। तत्र पश्यतु, गन्धशब्दः, गन्धशब्दस्य कथं भवति इति अस्ति। तत्र कश्चन किञ्चित् दीर्घः नियमः अस्ति। तत्र उत्त पूति सु सुरभि शब्देभ्यः परः गन्धशब्दः इत् इति आदेशं प्राप्नोति। गन्धस्येतुत्पूति सुसुरभिभ्यः इति सूत्रम्। गन्धस्येतुत्पूति सुसुरभिभ्यः इति तत् नियमः। गन्धशब्दः इत् इति आदेशं प्राप्नोति।
तर्हि तत्र कथं भवति पुनः अल्पार्थे विद्यमानः गन्धशब्दः बहुव्रीहौ इत् इति आदेशं प्राप्नोति उदाहरणानि दर्शयामि अल्पार्थे विद्यमानः गन्धशब्दः बहुव्रीहौ इत् इति आदेशं प्राप्नोति उपमानात् परः गन्धशब्दः अपि इत् इति आदेशं प्राप्नोति उपमानाच्च इति नियमः एकैकस्य उदाहरणं पश्यामः तत्र उत् इत्यस्य प्रथमम् इत्तिति भवति आदेशः इत्तिति आदेशः भवति इत्तिति आदेशः भवति चेत् तत्र इ इति अवशिष्यते यदा पश्यतु उद्गतः उद्गतः गन्धः यस्य सः उद्गन्धिः इति तत्र रूपं भवति उद्गतः गन्धः यस्य सः उद्गन्धिः इति उत् इति भवति चेत् इत् पूतिः गन्धः यस्य सः पूतिगन्धिः इति भवति इकारान्तशब्दः भवति शोभनः गन्धः यस्य सः सुगन्धिः इति भवति शोभन इत्यस्य स्थाने सु इति शब्दः भवति अव्ययं भवति शोभनः गन्धः यस्य सः इति सुगन्धिः इति भवति सुगन्धः इति न भवति सुरभिः गन्धः यस्य सः सुरभिगन्धिः इति अस्ति सुरभिगन्धिः इति भवति घृतस्य गन्धः गन्धः इत्यस्य तत्र अर्थः तत्र लेशः इत्यर्थः तत्र गन्धशब्दः लेशार्थेपि प्रयुज्यते गन्धमात्रम् इत्युक्ते लेशमात्रम् इत्यर्थः घृतस्य गन्धः यस्मिन् तत् घृतगन्धि भोजनम् अर्थात् भोजने तत्र घृतं स्वल्पमेव आसीत् इत्यर्थः घृतगन्धि भोजनं केवलं घृतस्य स्मेल् भवति घृतं तु नास्ति केवलं गन्धः अस्ति इत्युक्ते तस्य अत्यल्पतां दर्शयति तत्र मत्स्यस्य गन्धः इव गन्धः यस्याः सा मत्स्यगन्धिः इति वयं जानीमः यदा महाभारते सा शब्दः प्रसिद्धः मत्स्यगन्धः इव गन्धः यस्याः सा इति मत्स्यगन्धिः एतावदस्ति तस्य विवरणानि एतावन्ति सन्ति एवम् इतोपि एकमपि पश्यामः वयं पादशब्दस्यापि एवं संख्यापूर्वस्य सुपूर्वस्य च पादशब्दस्य किं भवति अकारस्य लोपः भवति इति अस्ति यदा तत्र उदाहरणं द्वौ पादौ यस्य सः द्विपाद इति न भवति अकारस्य लोपः भवति पादशब्दस्य अकारस्य लोपः भवति द्वौ पादौ यस्य सः द्विपाद शोभनौ पादौ यस्य सः सुपाद इति तत्र संख्यासु पूर्वस्य इति अस्ति एतावत् इतोपि नियमाः सन्ति तत्र तद्वयम् इदानीं द्वन्द्वसमासस्यापि अस्ति अव्ययीभावसमासस्यापि इतोपि अस्ति बहुव्रीहिसमासस्यापि केचन नियमाः इतोपि द्रष्टव्याः सन्ति तद्वयम् अस्माकम् अग्रिमसप्ताहस्य वर्गे वयं पश्यामः इदानीं वयम् अत्र तिष्ठामः कोऽपि तत्र प्रार्थनां करोति चेत् यदा शान्तिमन्त्रेण वयं समापयामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शांति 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 गुरुभ्यो नमः सर्वेषां शुभरात्रिः।